श्रीमहागणपतिस्तोत्रम् योगं योगविदां विभूत विविध व्यासंग शुद्धाशय प्रादुरभूत सुधारस प्रसृमर ध्यानास्पदाध्यासिनाम् आनंद प्लवमान बोध मधुर मोदच्छटा मेदुरम् तं भूमानमुपास्महे परिणतं दन्तावलास्यात्मना तारस्त्री परशक्ति काम वसुधारूपानुगम्यं विदुस् तस्मै स्तात्प्रणतिर्गणाधिपतये यो राज्ञाभ्यर्त्यते आमन्त्र्य प्रथमं वरेति वरदेत्यार्तेन सर्वं जनं स्वामिनमेव शमानयेति सततं स्वाहादिभिः पूजितः कल्लोलाञ्चलचुम्बिताम्बुदतता विद्रुक्ष्यमाम्भोनिधौ द्वीपे रत्नमगे सुरद्रुमवरान्मोदयकमेदस्विनी मूले कल्पतरोर्महामणिमगे पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना सत्कर्णिमयीमुं भजे चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विज विह्यग्रोत्पलपाशपङ्कजकरं शुण्डाग्रजाग्रद्घटम् आश्लिष्टं प्रियया सरोजकरया रत्नस्फुरद्भूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमासास्महे दानाम्भः परिमेदुरप्रस्रमर व्यालम्बिरोलम्बभृत सिन्दूरारुणगण्डमण्डयुगल व्याजात् प्रशस्तिद्वयम् त्रैलोक्येष्टविधानवर्णसुभगं यः पद्मरागोपमम् धत्ते स श्रियमातनोतु सततं देवो गणानां पतिः भ्राम्यनमन्दरघूर्णनापरवश क्षीराब्धिविचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्व सर्वशङ्कराः दिक्कान्ताघनचारचन्दनरसासारः श्रयन्तां मनः स्वच्छन्द प्रसर प्रलिप्तविततो हेरम्बदन्तत्विषः मुक्ताजालकरम्बित प्रविकसन्माणिक्यपुञ्जच्छटा कान्तः कम्बुकदम्बकुम्बित घनाम्भोज प्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरत तत् सन्ध्यावयस्याश्चिरम् हेरम्बस्य जयन्ति दन्तकिरणा कीर्णाः क्षरीरत्विषः शुण्डाग्राकलितेन हेमकलशेन वर्जितेन रक्षरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः दानामोदविलोनलुब्धमधुप प्रोत्सारणाविर्भवत् कर्णान्दोलनखेलनो विजयते देवो गणग्रामणीः हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले श्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन् न्यग्रोधस्य तले महाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया पाशाङ्कुशाभ्यां सह पश्चात् पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममेक्षवं धनुरिषून् पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्थले हस्तोद्यच्छुकशालिमञ्जरिकया देव्याधरण्या सह षट्कोणाश्रिसुषष्टुजङ्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणः प्रमदा सखाः प्रथुमः शोणाश्मपुञ्जत्विषः आमोदः पुरतः प्रमोद सुमुखौ तं चाभितो दुर्मुखः पश्चात् पार्श्वगतोऽस्य विघ्न इति यो विघ्न करतेति च आमोदादिगणेश्वर प्रियतमास्तैत्रमेव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्या मदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा तदपरा द्राविण्यमुः पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां स्थिता लोहितौ वर्षन्तौ वसुपार्श्वयोर्विलसतस्तौ शङ्खपदमौ निधि अंगान्यन्यवमातरश्च परितः शक्रादयोब्जाश्रया स्तब्धा ये कुलिशादयः परिपतत्
कालानलज्योतिषः इत्थम विष्णु शिवादि तत्त्वतमने श्रीवक्रतुण्डाय हूँ काराक्षिप्त समस्त दैत्य प्रवृणा भ्राताय दीप्तत्विषे आनंदेकर सावबोधलहरी विध्वस्त सर्वोर्मयी सर्वत्र प्रथमानुमुग्धमहसि तस्मै परस्मै नमः। सेवा हे वाकि देवासुर नर निकर स्वार कोटिर कोटि काटी व्याटी कमान द्युमणि सममणि श्रोणि भावेणिकानां राजन्नी राजन स्त्री सख चरण नख द्योत विद्योतमानः श्रेयः स्थेयः सदेयान् मम विलसदृशो बन्धुरं सिन्धुरास्यः एतेन प्रकटरहस्य मन्त्रमाला गर्भेण स्फुटतर संविदास्तवेन यः स्तौति प्रचुरतं महागणेशं तस्येयं भवति वंशवदात्रिलोकी। श्रीऋणहर गणेश स्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम् सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुभ छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गह शक्तिः गों कीलकं मम ऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुत संख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। योगं योगविदां विभूत विविध व्यासंग शुद्धाशय प्रादुरभूत सुधारस प्रसृमर ध्यानास्पदाध्यासिनाम् आनन्दप्लवमान बोध मधुर
मोदच्छटामेदुरं तं भूमानमुपास्महे परिणतं दन्तावलास्यात्मना तारस्त्री परशक्तिकामवसुधारूपानुगम्यं विदुस्तस्मैस्तात्प्रणतिर्गणाधिपतये यो राज्ञिणाभ्यर्त्यते आमन्त्र्य प्रथमं वरेति वरदेत्यार्तेन सर्वं जनं स्वामिनमेव शमानयेति सततं स्वाहादिभिः पूजितः कल्लोलाञ्चलचुम्बिताम्बुदतता विद्रुक्ष्यमाम्भोनिधौ द्वीपे रत्नमये सुरद्रुमवरान्मोदयकमेदस्विनी मूले कलपतरोर्महामणिमये पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना सत्कर्णिमयीमुं भजे चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विज विह्यग्रोत्पलपाशपङ्कजकरं शुण्डाग्रजाग्रद्घटम् आश्लिष्टं प्रियया सरोजकरया रत्नस्फुरदभूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमासास्महे दानाम्भः परिमेदुरप्रस्रमर व्यालम्बिरोलम्बभृत सिन्दूरारुणगण्डमण्डयुगल व्याजात् प्रशस्तिद्वयम् त्रैलोक्येष्टविधानवर्णसुभगं यः पद्मरागोपमम् धत्ते स श्रियमातनोतु सततं देवो गणानां पतिः भ्राम्यनमन्दरघूर्णनापरवश क्षीराब्धिविचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्व सर्वशङ्कराः दिक्कान्ताघनचारचन्दनरसासारः श्रयन्तां मनः स्वच्छन्द प्रसर प्रलिप्तविततो हेरम्बदन्तत्विषः मुक्ताजालकरम्बितप्रविकसन्माणिक्यपुञ्जच्छटा कान्तः कम्बुकदम्बकुम्बितघनाम्भोजप्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरत तत् सन्ध्यावयस्याश्चिरं हेरम्बस्य जयन्ति दन्तकिरणा कीर्णाः क्षरीरत्विषः शुण्डाग्राकलितेन हेमकलशेन वर्जितेन रक्षरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः दानामोदविलोनलुब्धमधुपप्रोत्सारणाविर्भवत् कर्णान्दोलनखेलनो विजयते देवो गणग्रामणीः हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले श्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन् न्यग्रोधस्य तले महाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया पाशाङ्कुशाभ्यां सह पश्चात् पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममेक्षवं धनुरिषून् पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्थले हस्तोद्यच्छुकशालिमञ्जरिकया देव्याधरण्या सह षट्कोणाश्रिसुषष्टुजङ्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणः प्रमदा सखाः प्रथुमः शोणाश्मपुञ्जत्विषः आमोदः पुरतः प्रमोदसुमुखौ तं चाभितो दुर्मुखः पश्चात् पार्श्वगतोऽस्य विघ्न इति यो विघ्नकर्तेति च आमोदादिगणेश्वर प्रियतमास्तैत्रमेव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्या मदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा तदपरा द्राविण्यमोह पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां स्थिता लोहितौ वर्षन्तौ वसुपार्श्वयोर्विलसतस्तौ शङ्खपदमौ निधि अङ्गान्यन्यवमातरश्च परितः शक्रादयोऽब्जाश्रया स्तब्धा ये कुलिशादयः परिपतत्कालानलज्योतिषः इत्थं विष्णुशिवादितत्त्वतमने श्रीवक्रतुण्डाय काराक्षिप्त समस्तदैत्यप्रवृणा भ्राताय दीप्तत्विषे आनन्देकरसावबोधलहरी
विध्वस्त सर्वोर्मयि सर्वत्र प्रथमानुमुग्धमहसि तस्मै परस्मै नमः। सेवा हेवाकि देवासुर नर निकर स्वार कोटिरकोटि काटी व्याटी कमान द्युमणि सममणि श्रोणि भावेणिकानां राजन्नी राजन स्त्री सख चरण नख द्योत विद्योतमानः श्रेयः स्थेयः सदेयान् मम विलसदृशो बन्धुरं सिन्धुरास्यः। एतेन प्रकटरहस्य मन्त्रमाला गर्भेण स्फुटतर संविदास्तवेन यः स्तौति प्रचुरतं महागणेशं तस्येयं भवति वंशवदात्रिलोकी। श्रीऋणहर गणेश स्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतं। सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुभ छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गह शक्तिः गों कीलकं मम ऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुत संख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। योगं योगविदां विभूतविविध व्यासङ्गशुद्धाशय प्रादुरभूतसुधारसप्रसृमर ध्यानास्पदाध्यासिनाम् आनन्दप्लवमानबोधमधुर मोदच्छटामेदुरं तं भूमानमुपास्महे परिणतं दन्तावलास्यात्मना। तारस्त्री परशक्तिकामवसुधारूपानुगम्यं विदुस् तस्मै स्तात्प्रणतिर्गणाधिपतये यो रागिणाभ्यर्त्यते।
आमन्त्र्य प्रथमं वरेति वरदेत्यार्तेन सर्वं जनं स्वामिनमेव शमानयेति सततं स्वाहादिभिः पूजितः कल्लोलाञ्चलचुम्बिताम्बुदतता विद्रुक्ष्य माम्भोनिधौ द्वीपे रत्नमगे सुरद्रुमवरान्मोदयकमेदस्विनी मूले कल्पतरोर्महामणिमगे पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना सत्कर्णिमयीमुं भजे चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विज विह्यग्रोत्पलपाशपङ्कजकरं शुण्डाग्रजाग्रद्घटम् आश्लिष्टं प्रियया सरोजकरया रत्नस्फुरदभूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमासास्महे दानाम्भः परिमेदुरप्रस्रमर व्यालम्बिरोलम्बभृत सिन्दूरारुणगण्डमण्डयुगल व्याजात् प्रशस्तिद्वयं त्रैलोक्येष्टविधानवर्णसुभगं यः पद्मरागोपमं धत्ते स श्रियमातनोतु सततं देवो गणानां पतिः भ्राम्यनमन्दरघूर्णनापरवश क्षीराब्धिविचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्व सर्वशङ्कराः दिक्कान्ताघनचारचन्दनरसासारः श्रयन्तां मनः स्वच्छन्द प्रसर प्रलिप्तविततो हेरम्बदन्तत्विषः मुक्ताजालकरम्बितप्रविकसन्माणिक्यपुञ्जच्छटा कान्तः कम्बुकदम्बकुम्बितघनाम्भोजप्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरत तत् सन्ध्यावयस्याश्चिरं हेरम्बस्य जयन्ति दन्तकिरणा कीर्णाः क्षरीरत्विषः शुण्डाग्राकलितेन हेमकलशेन वर्जितेन रक्षरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः दानामोदविलोनलुब्धमधुपप्रोत्सारणाविर्भवत् कर्णान्दोलनखेलनो विजयते देवो गणग्रामणीः हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले श्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन् न्यग्रोधस्य तले महाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया पाशाङ्कुशाभ्यां सह पश्चात् पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममेक्षवं धनुरिषून् पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्थले हस्तोद्यच्छुकशालिमञ्जरिकया देव्याधरण्यासः षट्कोणाश्रिसुषष्टुजङ्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणः प्रमदा सखाः प्रथुमः शोणाश्मपुञ्जत्विषः आमोदः पुरतः प्रमोदसुमुखौ तं चाभितो दुर्मुखः पश्चात्पार्श्वगतोऽस्य विघ्न इति यो विघ्नकर्तेति च आमोदादिगणेश्वर प्रियतमास्तैत्रमेव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्या मदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा तत्परा द्राविण्यमुः पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां स्थिता लोहितौ वर्षन्तौ वसुपार्श्वयोर्विलसतस्तौ शङ्खपद्मौ निधि अङ्गान्यन्यवमातरश्च परितः शक्रादयोऽब्जाश्रया स्तब्धा ये कुलिशादयः परिपतत्कालानलज्योतिषः इत्थं विष्णुशिवादितत्त्वतवने श्रीवक्रतुण्डायहुं काराक्षिप्त समस्तदैत्यप्रवृणा भ्राताय दीप्तत्विषे आनन्दैकरसावबोधलहरी विध्वस्त सर्वोर्मयी सर्वत्र प्रथमानुमुग्धमहसि तस्मै परस्मै नमः। सेवा हेवाकि देवासुरनरनिकरस्फारकोटिरकोटि काटी व्याटी कमान द्युमणि सममणि श्रोणि भावेणिकानां
राजन्नीराजनस्त्री सखचरणनख द्योतविद्योतमानः श्रेयःस्थेयः सदेयान्मम विलसदृशो बन्धुरं सिन्धुरास्यः एतेन प्रकटरहस्यमन्त्रमाला गर्भेण स्फुटतर संविदास्तवेन यः स्तौति प्रचुरतं महागणेशं तस्येयं भवति वंशवदात्रिलोकी। श्रीऋणहर गणेश स्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुभ छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गह शक्तिः गों कीलकं मम ऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुत संख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः।